श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण आनो भद्राः कृतवो जन्तु विश्वतो दब्धासो अपरीता स उद्भिदाः देवानो जथा सद्भिर्वृद्धे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरेजूयतां देवानां गुमरातिरभिनो निवर्ततां देवानां गुंसख्यामुपसे धीमावयन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहु महे।